श्री गणेशाय नमः। श्री उमा महेश्वराभ्यां नमः। श्री गुरुवे नमः। श्री भैरवाय नमः। भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकम्। भैरवं कवचं ब्रूहि यदि चास्ति कृपामयि। प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं देव्या वचः श्रुत्वा प्रहस्यातिशयं प्रभुः। उवाच वचनं तत्र देवदेवो महेश्वरः। बाटुकं कवचं दिव्यं शृणु मत्प्राणवल्लभे। चण्डिका तन्त्र सर्वस्वं बटुकस्य विशेषतः। तत्र मन्त्राद्यक्षरं तु वासुदेवस्वरूपकम्। शङ्खवर्णद्वयो ब्रह्मा बटुकश्चन्द्रशेखरः। आपदुद्धारणो देवो भैरवः परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्गप्रसिद्धये। प्रणवः कामदं विद्यालज्जाबीजं च सिद्धिदम्। बटुकायेति विज्ञेयं महापातकनाशनम्। आपदुद्धारणायेति त्वापदुद्धारणं नृणां। कुरुद्वयं महेशानि मोहने परिकीर्तितम्। बटुकाय महेशानि स्तम्भने परिकीर्तितम्। लज्जाबीजं तथा विद्यान्मुक्तिदं परिकीर्तितम्। द्वाविंशत्यक्षरो मन्त्र क्रमेण जगदीश्वरी। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। इसका जप कवच से पहले और बाद में सहयादि शलबार करें। अस्य श्री बटुक भैरव ब्रह्म कवचस्य भैरव ऋषिः अनुष्टुप् छन्दः। श्री बटुक भैरव देवता। मम श्री बटुक भैरव प्रसाद सिद्धयर्थे जपे विनियोगः। ॐ पातु नित्यं शिरसि पातु ह्रीं कण्ठदेशके। बटुकाय पातु नाभौ चापदुद्धारणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे वटुकाय च। सर्वदा पातु ह्रीं बीजं बाहोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं नम सर्वदा। ॐ ह्रीं पादो महाकालः पातु वीरासनो हृदि। ॐ ह्रीं कालः शिरः पातु कण्ठदेशे तु भैरवः। गणराट्
हितस्तथा। ॐ ह्रीं विश्वनाथ सदा पातु सर्वाङ्गं मम सर्वगः। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसो रक्षतु चण्डिका। आसिताङ्ग शिरः पातु ललाटं रुरुभैरवा। ॐ ह्रीं चण्डभैरव पातु वक्त्रं कण्ठं श्रीक्रोधभैरव। उन्मत्तभैरव पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशिकपाली जलिङ्गे भीषणभैरवः। संहार भैरव पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलम्। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयो। ॐ ह्रीं प्रणपानं समानं च उदानं व्यानमेव च रक्षतु द्वारमूले च दशदिक्षु समन्तत। ॐ ह्रीं प्रणवं पातु सर्वाङ्गं लज्जाबीजं महाभये। इति श्रीब्रह्मकवचं भैरवस्य प्रकीर्तितम्। चतुर्वर्गप्रदं नित्यं स्वयं देवप्रकाशितं। यः पठेत् शृणुयात् नित्यं धारयेत् कवचोत्तमम्। सदानन्दमयो भूत्वा लभते परमं पदम्। य इदं कवचं मे विचिन्तयेन्मन्मुखोदितम्। कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्येर्नि श्रीगणेशाय नमः। श्री